ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಇದಂ ಉಂಗಿತೀತ್ಯತ್ ಪರೋತ್ತಮಂ ಪುರಸ್ತಾತ್ ಜ್ಯೋತಿಃ ತಮಸಃ ವಯನವತ್ ಅಸ್ಥಾತ್ ನೂನಂ ದಿವಃ ದುಹಿತರಾಃ ವಿಭಾತೀಃ ಗಾತುಂ ಕೃಣವನ್ ಉಷಸಃ ಜನಾಯ ಅಸ್ಥೋಃ ಉಂಗಿತೆ ಚಿತ್ರಾಃ ಉಷಸಃ ಪುರಸ್ತಾತ್ ಮಿತಾಃ ಇವ ಸ್ವರಾವಃ ಅಧ್ವರೇಶೋ वे उंगिते व्रजस्य तमसः द्वारा उच्छन्तेः अव्रन् शुचाडः पावकाः उच्छन्तेः अद्य चितयन्त भोजान् राधः देयाय उषसः मघोनीः अचित्रे अन्तरिते पनयाः सन्तो अबुध्यमानाः तमसः विमध्ये कुवित् सह देवीः सनयाः नवः वायामः बभूयात् उषसः वः अद्य येन नवग्वे अङ्गीरे दशग्वे सप्त आस्ये रेवतीः रेवत् उषा यूयं हि देवीः ऋतयुक्भिः अश्वैः परे प्रयाथ भुवानानि सद्यः प्रबोधयन्तीः उषसः सन्तं द्विपात् चतुःपात् चरथाराजीवं कुवास्वित् आसां कतमा पुराणी या विद्धाना विदधोर्भूनां शुभं यत् शुभ्राः उषसः चरन्ति न विज्ञायन्ते सदृशीः अचर्याः ताः भद्राः उषसः पुरा आसुः अभिष्टेद्युम्नाः रतजात सत्याः यासु ईजानः शशमानः उक्थैः स्तुवन् शंसन् द्रवीणं सद्यः आप ताः आचरन्ति समना पुरस्तात् समानताः समनावप्रधानाः ऋतस्य देवीः सदा सह बुधानाः गवां न सर्गाः उषसः धरन्ते ताः इत नो एव समना समानीः अमितवर्णाः उषसः धरन्ति गुहन्तीः अभ्वम् असीतं वृषात्भिः शुक्राः तनोभिः शुचारः रचानाः रयिं दिवः दुहितरः विभातीः प्रजावन्तं यच्छत अस्मासु देवीः श्योनात् आवः प्रतिबुद्ध्यमानाः सुवीर्यस्यापतारः स्याम तत् वः दुहितरः विभातीः तत् वः दिवः दुहितरः विभातीः उपाब्रुवः उषसः उपाब्रुवे उषसः रज्ञकेतुः वयं स्याम यशसः दिनेषु तत् द्यौः च धत्तां पृथिवी च देवी प्रतीस्या सूनरी जनी उच्छन्ति परेश्वसोः दिवः अदर्शि दुहिता अश्वा इव चित्रा अरुषि माता गवां मृतवारी सखा भूत् अश्विनोः उषाः उत सखा असि अश्विनोः उत माता गवाम् असि उत उषः वस्वाः ईशिषे यवयत द्वेषसं त्वा चिकित्वित् सुनृता वरी प्रतिस्तोमैः अभुत्स्मैः प्रतिभद्राः अदृक्षत गवां न सर्गाः रश्पदाः आ उषाः अप्राः उरोज्र्याः आप पृषे विभा वरी वि आवः ज्योतिषातमाः उषाः अनुस्वधाम् अभा आद्यां तनोषे रश्मिभिः आ अन्तरिक्षम् उरो प्रियम् उषाः शुक्रेण ज्योतिषा तत् देवस्य सवितुः वार्यं महत् वृणीमहे असूरस्य प्रचेतसः छर्दिः येन दाशुषे यच्छति त्वना तत् नः महान् उत अयान् देवः अक्तुभिः दिवः धर्ता भुवानस्य प्रजापातिः पिशङ्गं द्रापिं प्रति मुञ्चते कविः विचक्षणः प्रथयन् आपृणन् उरु अजेदनत् सविता सुम्नम् उक्थ्यम् आ अप्राह रजांसि दिव्यानि पार्थिवा श्लोकं देवः कृणुते स्वाराधर्माने प्रबाहु इति अस्राक् सविता सवेमनि निवेशयन् प्रसुवन् अक्तुभिः दगात् अदाभ्यः भुवानानि प्रचाकाशत् व्रतानि देवः सविता अभिरक्षते प्र अस्राक् बाहु इति भुवानस्य प्रजाभ्यः धृतव्रतः महः अज्वस्य राजति त्रिः अन्तरिक्षं सविता महे तना त्रिरजांसि परेभ्योः त्रीणि रोचना तिस्रः दिवः पृथिवीः तिस्रः इन्वति त्रिभिः व्रतैः अभिनः रक्षति त्वना बृहत् सुम्नः सविता निवेशनः दगातः स्थातुः उभयस्यादः वशि सः नः देवः सविता शरमा यच्छतो अस्वैति क्षराय त्रिवरोथम् अंहसः आ अगन्नर्भूनां यः रत्न आ अगन्नर्भूनां सः नः देवः सविता शरमा यच्छतो अस्मे इति क्षराय त्रिवरोथम् अंहसः आ अगन्नर्भूनां इह रत्न
सविता शर्मा तस्मै क्षरारत्रिवरोधम आगन आगन देवऋतुभिर्वर्धा दक्षिणं दधा अगन् देवः ऋतु अगन् देवः भूनाम् इहार अगन् देवः ऋतुभिः वर्धातोऽक्षरं दधातो नः सवितासो प्रजामिषं सः नः क्षपाभिः अहभेजिन्वतो पद अहभेच्छादिन्वतो पदावन्तं ह्रीम् अस्मे इति सम् इन्वतो अभूत् देवः सविता वन्द्याः नो नः इदानीम् अह्नाः उपवाच्याः नृभिः वीयः रत्ना भजाति मानवेभ्यः श्रेष्ठं नः अत्र द्रवीणं यथा दधात् देवेभ्यः हि प्रथमं यज्ञेभ्यः अमृता त्वं सुवसि भागम् उत्तमम् आत इत दामानं सवितः वे ऊर्नुषे अनुचीना जीविता मानुषेभ्यः अचित्ति यत् चक्रमा दैव्ये जने दीनैः दक्षैः प्रभूति पुरुषत्वता देवेषु च सवितः मानुषेषु च त्वं नः अत्र स्वतात् अनागसः न प्रमीये सवितुः दैव्यस्य तत् यथा विश्वं धवानं धारयिष्यति यत् पृथिव्याः वरिमन् आसु अङ्गुरिः वर्ष्मन् दिवः सुवति सत्यं स्यात् इन्द्र ज्येष्ठान् बृहत्भ्यः पर्वतेभ्यः क्षयान् येभ्यः सुवसि पस्त्यवतः यथा यथा पतयन्तः विएमिरे एव तस्थो सवितरिति सवायाते ये ते त्रिः अहन् सवितरिति सवासाः दिवे दिवे सौभागम् आस्वन्ति इन्द्राः द्यावा पृथिवी इति सिन्धोः अतभिः आदित्यैः नः अदितिः शर्मारिंशत् कः वः त्राता वसवः कः वरोता द्यावा भूमि इति अदिते त्रासीथां नः सहीयसः वरुणामित्रामर्तात् कः वः अद्धरे वरीवः धाति देवाः प्राये धामानि पूर्व्यानि अर्चान् वीयत् उच्छान् वियोताराः अमूराः विधाताराः वीते दधो अदस्राः रतधीतरः रुरुचन्त दस्माः प्रापस्त्याम् अदितिं सिन्धुम् अर्कैः स्वस्तिम् ईडे सख्याय देवीम् उभे इति यथा नः अहानि इति निपाताः उषसा नक्ताः करताम् अदब्धे इति वि अर्यमा वरो नः चेति पन्थाम् ईशः पतेः सुवितं गातुम् अग्निः इन्द्रा विष्णु इति इन्द्रवत् उङ्गिति सुस्तवाना शर्मा नः यन्तम् अमवत् वरोथम् पर्वतस्य मरुताम् अवांसि देवस्य त्रातुः अव्रीभगस्य पात् पतेः जन्यात् अम्हासः नः मित्रः मित्र्यात् उत नः उरुष्येत् नो रोदसी इति अहीना बुद्धेन स्तुवीता देवी इति अप्येभिः इष्टैः समुद्रं न संचराने शनिश्वाः घर्म स्वर्धः नद्याः अपाभ्रन् न हि मित्रस्य वरोनस्य धासिम् अर्हामसि प्रमियं सानो अग्नेः अग्निः ईशे वसव्यस्य अग्निः महः सौभागस्य तानि अस्मभ्यं रासते उषाः मघोनि आवः सून्द्रते वार्या पुरु अस्मभ्यं वादिनीवति तत् सो नः सविता भगाः इन्द्राः नः राधा सा आगमत् मही इति द्यावा पृथिवी इति इह ज्येष्ठे इति रुचा भवतां शुचिरातभिः अर्कैः यत् सीं वरिष्ठे इति बृहति इति विमन्वन् रुवतः उक्षाः प्रथानेभिः एवैः यत् सीं वरिष्ठे इति बृहति इति विमन्वन् रुवतः उक्षाः प्रथा रुवतः उक्षाः सीवृष्ठे पृथिवी यत्सीं वरिष्ठे बृहतीवी मन्वन् रुवद्धोक्षा प्रथानेभिरे वरिष्ठे इति बृहति इति मन्वन् रुवतः उक्षा प्रथानेभिः एवैः देवेभिः देवी इति देवेभिः यजते इति यजत्रेः अमीनति इति तष्ठतुः क्षमाने इति ऋतवारी त्रितवारी अद्रुहा देवपुत्रेति देवपुत्रे यज्ञस्य नेत्री इति शुचिरातभिः अर्कैः सः इति सु अपाः भवानेषु आशा यः इमे इति द्यावा पृथिवी इति ददाना उर्वी इति गभीरे इति रदासि इति सुमेके इति सुमेके अवंशे धीराः शच्या आसम् ऐरत्
नो रोदसी इति बृहद्भिः नः वरूथैः पत्नीवत्भिः इषयन्ति इति जोषाः रुचि इति विश्वे इति इचते इति निपातं प्रवामहि द्यवि इति अभि उपस्तुतिं भरामहे शुचि इति उपप्रशस्तरे पुनाने इति तन्वा मिथः स्वेन दक्षेण राजथः ऊह्याथे इति सनात् ऋतं मिहि इति मित्रस्य साधतः तरन्ति इति पिप्राति इति ऋतं परियज्ञं निषेधथोः क्षेत्रस्य पतेना वयं हितेन इव जिरामसि गाम् अश्वं पोषयित्नो आसः नः मराति ईदृशे क्षेत्रस्य पते मधुमन्तम् ऊर्विं धेनुः इव पदाः अस्मासो धक्ष्व मधुश्रुतं खतम् इव सुपोतं मृतस्य नः पतायः मृयन्तो मधुमतीः ओषाधीः द्यावाः आपाः मधुमते नः भवतो अन्तरिक्षं क्षेत्रस्य पतेः नः क्षेत्रस्य पतेः मधुमान् नः अस्तु अरिष्यन्तः अनु एनं चरेम शुनं वाहाः शुनं नराः शुनं कृषतो लाङ्गानं शुनं वरत्राः बध्यन्तां शुनम् अष्ट्राम् उत इङ्गिरा शुना आसीरौ इमां वाचं दुषेथाम् इति दिवि चक्रतुः पयाः तेन इमाम् उपासञ्चितम् अरवाची सुभगे भवासीते वन्दामहे त्वा यथा नः सुभगा असासि यथा नः सुफला असासि इन्द्रः सीतां निगृह्णातो तां पूषा अनो यच्छतो सा नः पयस्पति दुहाम् उत्तरां समां शुनं नः फालाः विकृशतो भूमिं शुनं कीलाशाः भीयन्तो वाहैः शुनं पर्जन्याः मधुना पयः भे शुना सीरा शुनम् अस्मासु धत्तम् समुद्रात् ऊर्मिः मधुमान् उत आरत् उपा अंशनासम् अमृता त्वम् आनट खतस्य नाम गुह्यं यत् अस्ति जिह्वा देवानाम् अमृतस्य नाभिः वयं नाम प्राब्रवाम खतस्य अस्मिन् यज्ञे धारयाम नमःभिः उपा ब्रह्मा शिणवते शस्यमानं चितोः शृङ्गः अवमीत् गौरः एतत् चत्वारि शृङ्गाः त्रयः अस्य पादाः द्वे इति शीर्षे इति सप्तहस्तासः अस्य त्रिधा बद्धः वृषभः रोरवीति महादेवः मर्त्यान् आविवेश त्रिधा हितं पनिभिः गुह्यमानं गवीदेवासाः घतम् अनु अविन्दन् इन्द्रः एकं सूर्यः एकं दिदान वेनात् एकं स्वधरा निहितचक्षुः एताः अर्षन्ति हृद्यात् समुद्रात् शतव्राजाः रिपुना न अवचक्षे घतस्य धाराः अभिचाकषिमि हिरण्यजाः मेतसः मध्ये आसां सम्यक् स्रवन्ति सरिताः न धेनाः अन्तः हृदा मनसा पूयमानाः ये ते अर्षन्ति ऊर्मिदाः घृतस्य मृगाः इव क्षिपणोः ईशामानाः सिन्धोः इव प्रअध्वने शूखनासाः वातप्रमयः पतयन्ति यह्वाः घृतस्य धाराः अरुषः न काष्ठाः भिन्दन् ऊर्मिभिः पिन्वामानः अभिप्रवन्त समाना इव योषाः कल्याण्याः स्पयामानासः अग्निं घृतस्य धाराः घृतस्य धाराः संविधाः न सन्ताताः दुशानः हर्यति जातवेदाः कन्याः इव वहतुम् एतवै उङ्गिति अंजी अञ्जानाः अभिचाकषिमि यत्र सोमः सूयते यत्र यज्ञः घृतस्य धाराः अभितते पवन्ते अभि अर्षत सुतिं गव्यम् आदिम् अस्मासु भद्राद्रवीणानि दत्त इमं यज्ञं नयत देवतानः घृतस्य धाराः मधुमते भवन्ते धामन्ते विश्वं भवानम् अधिष्ठितं हृदि समुद्रे अन्तर्ते हृदि समुद्रे अन्तः आयुषि न ते विश्वं भवानम् अधिष्ठितम् अन्तर्ते समुद्रे हृदि अन्तः आयुषि अपाम् अनीके संइथेयः आभृतः तम् अश्यामा मधुमन्तम् ऊर्मिम् अबोधि ॐ विश्वेश्वराय संइथेयः आभृतः तम् अश्यामा मधुमन्तं ते ऊर्मिम् अबोधि अग्नि ऊर्मिम् अबोधि अग्निः संविधा जनानां पतिधेनुम् एव यतीम् उषसं यह्वाः एव प्रवयाम् उत जिहानाः प्रभानवः सिसते नाकम् अच्छा अबोधि होता यथा देवान् ऊर्ध्वा अग्निः
अबोधि होता यथा देवान् ऊर्ध्वः अग्निः संविधाः सुमनाः प्रातः अस्तात् संविद्धस्य ऋषात् अदर्शि पादाः महान् देवः तमसः निः अमोचि यत् ईं गणस्य रशनाम् अजीगरति शुचिः अङ्क्ते शुचिभिः गोभिः अग्निः आत् दक्षिण युज्यते वाजयन्ती उत्तानाम् ऊर्ध्वः अथयते जुहुभिः अग्निम् अच्छादेव यतां मनांसि चक्षुंषि इव सूर्ये संचरन्ति यत् ईं सुवाते इति उषसा विरूपेति विरूपे श्वेतः वाजी जायते अग्रे अह्नां जनिष्ठा हि जैन्यः अग्रे अह्नां हितः हितेषु अरुषः वनेषु दमे दमे सप्तरत्नारथानः अग्निः होतानि ससाद इजीयान् अग्निः होतानि असीदते इजीयान् उपस्थे मातुः सुरभौ उङ्गिति लोके युवा कविः पुरुणिः स्थः रत वा धर्ता कृष्टीनाम् उत मध्ये युद्धः प्राणोत्यं विप्रम् अध्रेषु साधम् अग्निं होतारम् ईडते नमः भि आयः तथा न रोदासि इति ऋतेन नित्यं मृतन्ति वादनं घतेन मार्जाल्याः मृज्यते स्वेदमूनाः कवे प्रशस्तः अतिथि शिवः नः सहस्रशृङ्गः वृषभः रत ओजाः विश्वान् अग्ने सहसा प्रासि अन्यान् प्रासद्यः अग्ने अतीयेषु अन्यान् आविः यस्मै चारुत्तमः बभूथ अग्ने अतीयेषु प्रासद्यः अग्ने अतीयेषु अन्यान् येषि अन्यान् आविः यस्मै चारुत्तमः बभूथ ईलेन्यः वपुष्याः विभा वा प्रियः विशाम् अतिथिः मानुषीणां तुभ्यं भरन्ति क्षितराः यविष्ठा बलिम् अग्ने अन्तीतः आ उत दूरात् आ भन्दिष्टस्य सुमतिं चिकिद्धि बृहत् ते अग्ने महेशरमा भद्रम् आ अद्य रथं भानुमन्तम् अग्ने तिष्ठा यजतेभिः समन्तं विद्वान् पथीनां रु अन्तरिक्षम् आ इह देवान् हविः अद्य आदवक्षि अवोचाम कवये मेध्याय वचः वन्दारो वृषभाय वृष्णे गविष्ठिरः नमसा स्तोमम् अग्नो दिवि इव रुक्मम् उर्व्यञ्चम् अश्रेत् कुमारं माता युवतिः सम्मुग्धं गुहा विभर्ति न ददाति पित्रे अनेकम् अस्यानामिनते जनासः पुरः पश्यन्ति निहितम् अरतो कम् एतं त्वं युवते कुमारं पेशी विभर्षि महिषी ददान पूर्वीः हि गर्भाः शरदाः ववर्धा अपश्यं जातं यत् असूत माता हिरण्यदन्तं श्रुतिवर्णम् आरात् क्षेत्रात् अपश्यम् आयुधा विमानं विदानः अस्मि अमृतं विपृक्वात् किं माम् अनिन्द्राः कणवन् अनुक्ताः क्षेत्रात् अपश्यं तनुतरिते चरन्तं सोमत यूथं न पुरुषोभामानं न ताः अगभ्रन् अजानिष्ठा हि सः पलिग्निः इति युवतराः भवन्ति के मे मर्यकं वीयवन्त गोभिः न येषां गोपाः अरानः चित् आसा ये ईं जगृभुः अवाते सजन्तो अचाति पश्वः उपानः चिकित्वान् वसां राजानं वसतिं जनानाम् अरातयः नीरथो मर्त्येषु ब्रह्माणि अत्रेः अवातं सजन्तो निन्दिताराः निन्द्यासः भवन्तो शोनशेपं चित् निदीतं सहस्रात् यूपात् अमुञ्चः अशामिष्टा हि सः एव अस्मत् अग्ने विमुक्तिपाशान् होतरिति चिकित्वः इह तो सद्य हृणीयमानः अपाहि मत् अय्येः प्रामे देवानां व्रतपाः उवाच इन्द्रः विद्वान् अनुहि त्वारदक्षा तेन अहम् अग्ने अनुशिष्टः अगां विज्योतिषा बृहता भाति अग्निः आविः विश्वान् कृणुते महे त्वा बृहता बृहता अग्निः आविः विश्वान् कृणुते महे त्वा प्रादेवीः मायाः सहते एवाः शिशीते शृङ्गे इति रक्षसे विनिक्षे उत स्वानासाः दिवि सन्तु अग्नेः तिक्म आयुधाः रक्षासे हन्त वै उङ्गिति मदेचित् अस्या प्रारचन्ति भामाः न वरन्ते परे बाधाः अदेवीः
एतं ते स्तोमं तवे जाता विप्राः रथं न धीराः सु अपाः अतक्षं यदि इत अग्ने प्रतीत्वं देवाहर्याः स्वाहवतीः अपः येन जरेम तवे ग्रेवाः वृषभः ववृधानः शत्रुवाः सम् अजाति वेदाः अशत्रु त्विग्रीवो वृषभो वावधानो शत्रुवा अर्यसमाजाति वेदाः त्विग्रीवाः वृषभः ववृधानः अशत्रुः अशत्रु अर्यः सम् अजाति वेदाः इति इमम् अग्निः अमृताः अवोचन् बर्हिष्माते मनावे शरमारंशत् हविष्माते मनावे शरमारंशत् कः वः त्राता वसवः त्वाम् अग्ने प्रथमः तम अग्ने वरोनः जादासे यते तम मित्रः भवसि यते समिद्धः त्वे इति विश्वे सहसः पुत्रा देवाः तम इन्द्राः दाशुषे मर्त्याद त्वं अर्यमा भवसि यत् कनीनां नामा स्वधा वन्न गुह्यं बिभर्षि अंजन्ते मित्रं सुधेतं न गोभेः यत् दम्पाति इति दम्पाति स मानसा कनोषि तवा श्रिये मरुताः मर्दयन्त रुद्रायत् ते दनेमाचारो चित्रं पदं यत् विष्णोः उपमं निधायि तेन पासि गुह्यं नाम गौनां तवा श्रिया सदृशाः देवाः पुरुदधानाः अमृतं सुपन्ता दशस्यन्ताः न काव्यैः परः अस्ति स्वधा वः विषः च यस्याः अतिथिः भवासि सः यज्ञेन वनवत् देवामर्तान् वयम् अग्ने वनयाम त्वा ऊताः वसुरवः हविषा बुद्ध्यामानाः वयं मर्ये विरथेषु अह्नां वयं रारासः सः पुत्रमर्तान् यः नः आगाः अभियेन भराति अधि इत अघम् अघ शंसेरथाता दहि चिकित्वः अभिषस्तिम् एताम् अग्ने यः नः मर्चराति द्वरेण त्वाम् अस्याः विउषि देवा पूर्वे दूतं गृह्णानाः अयजन्तः हव्यैः संस्थेयत् अग्ने ईयासेरीणां देवः मर्तैः वसुभिः इद्यमानः अवास्पति पितरं योधे विद्वान् पुत्रः यः ते सह सूनो इति ऊहे कदा चिकित्वः अभिचक्षसे नः अग्ने कदा रथचित् यातयासे भूरि नाम वन्दामानः दधाति पिता वसो इति यदि तत् जोषयासे कुवित् देवस्य सहसा चकानः सुम्नम् अग्निः वनते ववृधानः त्वम् अङ्गादरितारं विष्ठा विश्वानि अग्ने दहिता अतिपरिषि स्तेनाः अदृश्यन् रिपवाः जनासः अज्ञातकेताः वृथिनाः अभूवन् इमे यामासः तुद्रिक् अभूवन् वसावे वातत् इत आगाः अवाचि न अह अयम् अग्निः अभिशस्तरे न ऋषाते ववृधानः परादात् त्वाम् अग्ने वसुपतिं वसो नाम अभिप्रामन्दे धरेषु राजन् त्वरावादं वादयन्तः दिरेम अभिस्याम पुत्सुतेः मर्त्यानां हव्यवाट् अग्निः अजरः पुराणः विभोः विभावासुदशेकः अस्मे इति स्वगारः पत्याः सम इषाः हृदिः अस्पद्र्याग सम निमेः शवांसि विषां कविं विष्पतिं मानुषीणां शुचिं पावकं घतपृष्ठम् अग्निं निहोतारं विश्वविदं दधिध्वे सह देवेषु वनते वार्याणि शुस्व अग्ने इलाजा दोषाः यतामानः रश्मिभिः सूर्यस्य दिशस्वानः संविधं जातवेदः आच देवान् हविः अद्य आदवक्षि दुष्टाः दमूनाः अतिथिः दुरोणे इमं नः यज्ञम् उपायाहि विद्वान् विश्वाः अग्ने अभिजाः विहत्या शत्रु यताम् आभरा भोजानानि वधेन दस्यं प्राहि चातयस्व वयाः कृण्वानः तन्वे स्वादि पिपर्षि यत् सह पुत्रा देवान् सह नः अग्ने पाहि नृत्तमावादे अस्मान् वयं ते अग्ने उक्थैः विधेम पदं दाशेम सुस्ते पदं ते अग्ने उक्थैः विधेम पदं हव्यैः पावका भद्र शोचे अस्मे इति रयं विश्ववारं सम इन्वास्मे ते विश्वानि द्रवीणानि धेः अस्माकम् अग्ने अध्वरं दिशस्व सह सूनो इति त्रिसहस्रथा हव्यं वयं देवेषु सुकृताः स्याम शरमाना नः त्रिवरूथेन पाहि
विश्वानि नः गः जात वेदः सिन्धुं न नावादः इता अति परिषि अग्ने अत्रिवत नमासा गणानः अस्माकं बोधि अविता तनूनां यः त्वा हृदा कीरिणा मन्यामानः अमर्त्यं मर्त्याः जोहावीमि जात वेदः यशाः अस्मासु देहि प्रजाभिः अग्ने अमता त्वम् अस्यां यस्मै त्वं शक्वते जात वेदः उङ्गिति लोकम् अग्ने कणवः स्योनम् अश्विनं सह पुत्रिणं वीरवन्तं गोमन्तं ह्रीं नशते स्वस्ति सामित्थाय शोतशे घतं तीव्रं जुहोतना अग्निये जात वेदसे न राशंसाः सुसूदति इमं यज्ञम् अदाभ्यः सुखैः रथेभिः पूर्णमदाः वेपथस्वाभिर्क सामिद्धः नः सामिद्धारा शोतशे घतं तीव्रं जुहोतना अग्निये जात वेदसे न राशंसाः सुसूदिति इमं यज्ञम् अदाभ्यः कविः मधु अस्त्यः सुखैः रथेभिः ऊतये ऊर्णमदाः विप्रथस्वाभिरकाः नः ऊतये रथेभिः ऊतये ऊर्णमदाः विप्रथस्वाभिरकाः नः ऊतये ऊर्णमदा विप्राथस्वाभ्या अर्का अनुशत ऊर्णमदाः वेपथस्वा अभिरकाः ऊतये अभिरकाः अनुशत भवानः शुभ्रा सातये देवीः द्वारः विश्रद्धं सुप्रअयनाः नः ऊतरे प्रायज्ञं प्रणीतना सुप्रतीकेति सुप्रतीके वयः वधा यह्वी इति ऋतस्य मातरा दोषाम् उषसम् इमहे वातस्य पत्मन् ईलिता दैव्या होतारमनुषः इमं नः यज्ञम् आगतं सुखै शिवः तुष्टः इह आगहे विभोः पोषे उतात्मना यज्ञे नः उत अव यत्र वेत्था वनस्पते देवानां गुह्यानामानि तत्र हव्यानि गमदा स्वाहा अग्निरे वरुणादा स्वाहा इन्द्राद मरुतभ्यः स्वाहा देवेभ्यः हविः अग्निं तं मन्ये यः वसुः अस्तं यं यन्ति आदवः अस्तं धेनवः अस्तं अरवन्तः आशवाः अस्तं नित्यासः वादिनः इशं स्तोत्रभ्यः आभर अग्निः वादिनं विषय ददाति विश्वतर्षिणिः अग्निः राडे आभुवं सः प्रीतः याति वार्यम् अग्निं तं मन्ये यः वसुः अस्तं यं यन्ति आदवः धेनवः अस्तं मरवन्तः आशवाः अस्तं नित्यादः वादनाः इशं स्तोत्रभ्यः आभर सः अग्निः यः वसोः गुणे सं यम् आयन्ति धेनवाः सम् अरवन्तः रघध्रुवः सं जातासः सूर्याः अग्निः वादिनं विषय ददाति विश्वतर्षिणिः अग्निः राडे आभुवं सः प्रीतः याति वार्यम् आते अग्ने धीमिः द्युमन्तं देव अधरं यत् हास्याते पनीयसी सम् इति दीदयाति द्यवि ऋचा हविः शुक्रस्य ज्योतिषः पते सुचन्द्रादस्मा विश्वाते हव्यवाटे तुभ्यं हूयते प्रो इति ते अग्निराः अग्निशो विश्वं पुष्यन्ति वार्यं ते हिन्विरे ते ईशन्यन्ति आनुषक तवात्ये अग्ने अर्थदाः मही व्राधन्ता वाजिनाः ये पत्वभिः शफानां व्रजा भरन्ता गोनां नवाः नः अग्ने आभरा स्तोत्रभ्यः सुक्षितिः इशाः ते स्यामा ये आनृचुः त्वा दूतादः दमे उभे इति चन्द्रसर्पिषाः दरवि इति श्रीनिशे आसने उतो इति नः उत पुपूर्याः उक्थेषु शवसः पते एव अग्निम् अचुर्यमोहो गीभिः यज्ञेभिः आनुषक दधात अस्मे इति उत तत् अश्वं सखायः संवः सम्यञ्चं इशं स्तमं च अग्नये वरिष्ठाडाक्षितीनाम् ऊर्जः नप्त्रेदहस्पते कुत्राचित् यस्य संरतोरन्वाः नराः सदाने अर्हन्तः चित् यम् इन्धते सं जनयन्ति जन्तवाः सं यत् इषः वनामहे सं हव्यामानुषाणाम् उत द्युम्नस्य शवासा ऋतस्य रश्मिम् आददे सः स्माक्नोति केतुम् आनक्तं चित् दूरे आसते पावकः यत् वनस्पतीन्
वनस्पतेन प्रास्मामिनाति अचराः अवास्मा यस्यावेशाने स्वेदं पथिषो जुह्वाति अभीमः स्वजेन्यं भूमा पृष्ठा इव रुरुः यं मर्त्याः स्पृहं विदते विश्वस्याधायासे प्रास्वादानं वितो नाम अस्ततातं चित आरवे सह हि स्म धन्वा आक्षितं दाता न दाति आपशुः हिरिश्वशुः ऋति दन्न ऋभुः अनेभृष्टतविषिः श्रुतेः स्म यस्मै अत्रिवत् प्रास्वधेतिः इवारीयाते सोः असुता माता क्रानायत आनशे भगम् आयहाते सर्पिः आसुते अग्नेशम् अस्ति धादासे आ येषो द्युम्नम् उत शवाः आ चित्तं मर्त्येषु धाः इति चित् मन्यम् अध्रिजाः त्वा दातम् आ पशुं ददे आत् अग्ने अप्रणतः दस्यो न इषः आत् अग्ने अप्रणतः अत्रिः रदह्यात् दस्यो न इषः रदह्यात् ಅಂದ್ರೆ ससह्यात् ಅಂದ್ರೆ त्वाम् अग्ने रतजवाः समईथिरे प्रत्नं प्रत्नासाः ऊतरे सह गता परचन्द्रं यदतं विश्वधायसं दमोनसं ग्रहपातिं वरेण्यं त्वाम् अग्ने अतिथिं पूर्यं विशाः शोतिः केशं ग्रहपातिं निषेदिरे बृहत् केतं पररूपं धनस्फुतं शरमानं अवासं दरत विषं त्वाम् अग्ने मानुषीः ईलते विशाः होत्रा विदं द्वीतिं रत्नधातावं गुहा सन्तं सुभगा विश्वदर्शतं तवे स्वनसं इदं गता श्रियं त्वाम् अग्ने धरणसिं विश्वधा वयं गीहिभे गणन्ताः नमसा उपासेदिमा सह नः दुषस्वासं विधानः अङ्गिरः देवः मर्तस्य यशसा हृदेतिभ्यः त्वम् अग्ने पररूपाः विषे वेशे वदाः रथासि प्रत्नथा परसुता पुरूणि अन्ना सहसा वीरादसि त्विषेः सा ते त्विषानस्य न आधृरे त्वाम् अग्ने संविधानं निविष्ठा देवाः दूतं चक्रिरे हव्यवाहनं त्रयासं खत योनिम् आहोतं त्वेषं चक्षुः दधिरे चोदरत माति त्वाम् अग्ने प्रदिवाः आहोतं खतैः सुम्नडवाः समिधासं ईधिरे सः ववधानः ओषाधिभिः उक्षितः भीद्र्यांसि पार्थिवा वीतिष्ठसे त्वाम् अग्ने हविष्पन्तः देवं मर्ता सह ईलते मन्ये त्वा जातवेरसं सह हव्यावक्षि आनुषक अग्निः होता दास्वातः क्षयस्य वृक्तबर्हिषः सं यज्ञासाः चरन्ति यं संवादासः शवस्यवाः उतास्म यं शिशुं यथा नवं धनिष्ठा अरनि इति धर्तारं मानुषीणां विशाम् अग्निं अद्धरम् उतास्मद् गृभीयसे पुत्रः न ह्वार्याणां पुरूयः दग्धा असीवना अग्ने पशुः न यवासे अथास्म यस्यार्थराः सम्यक् संयन्ति धूमिनाः यत् ईम् अहात्रितः दिवि उपाध्माता इव धमातिर्षीते मातरि यथा तव अहम् अग्ने ऊतिभ्यः मित्रस्य च प्रशस्तिभ्यः द्वेषः युताः न दुः इता तुर्याम मर्त्यानां तं नः अग्ने अभि नराः रयं सहस्वः आभरा सः क्षेपयत् सः पोषयत् भवात् वादस्य सातरे उत यथि पतसो नः वृथे अग्ने ओदिष्ठं हरिः ओम्।